चरणं शरणं गच्छामि। फरवरी मासाय मासिकपत्रम्। इदं P3Y मासिकपत्रस्य संस्कृतभाषायाम् अनुवादः अस्ति। P3Y शिक्षिका वा प्रेरका श्रीमती भारतीया महोदया तत्त्वावधाने कुर्वन् इदं मासिकपत्रम् 1 फरवरी 2025 तारिकात् आगामी 1 मार्च 2025 तारिकापर्यन्तम् इदं सम्पूर्णमासं भवतः सर्वान् जनान् परमजीयः शक्त्या महन्ति लाभा लभ्यन्ताम्। पत्रस्य पूर्वाणि 8 वाक्यानि सन्ति। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। नवमे वाक्ये वदिष्यन्ति। हे परम जी, इदं फरवरी मासस्य मासिकपत्रे स्वशक्तिं यच्छ। अधुना इदं पत्रं कृत्वा इदं सम्पूर्णमासम् अतीव सुखकारी भवन्तु इति भवते निवेदनम् अस्ति। परम जी, इदम् आगामी मासं मम व्यापार वा जीविका हेतु अतीव सुखकारी भवतु। अतीवायेदताम् अभिवृद्धियेदतां यथोचित प्रकारेण धनार्जनं करवाणि, उचित प्रकारेण व्ययं करवाणि, अर्जित धनस्य किञ्चित् धनं P3Y प्रचारे प्रसारे अपि व्ययं कर्तुं शक्नोमि। परिश्रमेण अर्जितं धनम् अपव्यये, औषधिशुल्के, चिकित्सकस्य शुल्के अपव्ययं न भवन्तु। एतदर्थं प्रति रविवासरे प्रातः 11 वादने भूयमाना लाइव ऑनलाइन वा ऑफलाइन P3Y लक्ष्मी समृद्धि कक्षे अवश्यम् उपस्थिष्यामि। अपि च गूगल मीटे भूयमाना लक्ष्मी समृद्धि अनुसंधान कक्षाम् उपस्थितं भूत्वा अहम् अतीव सुखिनः धनिनः भवामि इति शक्तिं मां प्रयच्छ। परम जी, अस्मिन् मासे भूयमाना बसंत पंचमी कक्षे 2 फरवरी 2025 परम जीः कृपया मां सरस्वतीं प्रसिद्धं कृत्वा स्वसन्तानानाम् उज्ज्वल भविष्यं तथा सुखद जीवन वृत्ति हेतु सामूहिक पत्रं कृत्वा शक्तिं लब्धिष्यामि। परम जी, P3Y कृत्वा मम वैवाहिक जीवनं भूरि सफलाः सम्पन्नाः समृद्धाश्च भवन्तु। आवां दम्पती सर्वश्रेष्ठ साधकः भवताम्। शिव पार्वती सदृशं सुखकारी जीवनयापनं करवाणि। आवां पति पत्न्योर्मध्ये अनुकूलता, स्नेह, प्रेम, विश्वास एधावः। परम जी, मम संतानानां वैवाहिक योगं परिस्थितिनुसार स्वयंवत् शीघ्रं भवन्तु। अनुकूल वर वा वधू प्राप्नुवन्। एतत् हेतु P3Y महाशिवरात्रि उत्सव कक्षे 26 फरवरी 2025 परमधाम 1337 सेक्टर 19 परमधामम् आगत्य अथवा इलेक्ट्रॉनिक माध्यमेन अवश्यम् उपस्थिष्यामि। ऋतुपरिवर्तनस्य दुष्प्रभावेण आपदा विपदया सर्दी, कासः, कफ आदि संक्रामक विषाणुभिः ऋतोः सम्बन्धी अन्यरोगेण सुरक्षार्थं रोगप्रतिरोधक्षमताम् एधार्थं परं विभूतिं धारयित्वा परं प्रतीकं वा परं शक्तिजलं स्नानजलेन सह मिश्रितं कृत्वा स्नानविधिं कृत्वा परं तैलं प्रयोगं करिष्यामि। अन्य केनापि प्रकारस्य रोगेण सुरक्षार्थं 23 फरवरी 2025 अन्त्ये रविवासरे सायं 7 वादने P3Y मासिक रोग निवारण कक्षां तथा गूगल मीटे भूयमाना P3Y रोग निवारण अनुसंधान कक्षे अवश्यम् उपस्थिष्यामि। परम जी, पितॄणाम् आशीर्वादम् अनुकूलता च मम परिवारे सदैव भवन्तु। प्रतिबन्धित कार्याणि शीघ्रं पूर्णं भवन्तु। पितरः तृप्तं भूत्वा वंशजनानाम् आशीर्वादं यच्छत्। अपि च केनापि प्रकारस्य भाग्यदोषात्, परिस्थितिदोषात्, कुदृष्टिप्रभावात्, मायावी शक्तिप्रभावात्, विरोधिनां कुप्रभावात्, ग्रहदोष, वास्तुदोष, कालसर्पदोष निवारणार्थं P3Y सजीव अमावस्या कक्षां 27 फरवरी 2025 अवश्यम् उपस्थिष्यामि। अधिकतमं लाभार्थं यथासंभव स्वगृहे P3Y अमावस्या गूगल मीट कक्षाया
आयोजनं करिष्यामि। परमजी मह्यं शब्दानि यच्छ, वाणीं यच्छ, मनोबलं यच्छ। P3Y कृत्वा अहम् आत्मविश्वासी भवामि, स्थिरबुद्धिः भवामि। भव P3Y प्रचारं कृत्वा मम वाचनक्षमता कुशलता च एधै, येन अहम् अज्ञातेषु जनेषु अपि P3Y निमन्त्रणपत्रेण P3Y गुड्लक् कार्डेन भूरि प्रचारं कर्तुं शक्नोमि, इच्छापूर्तिशक्तिं लब्धुं शक्नोमि। अधिकतमं जनान् P3Y वेल्फेयर फाउण्डेशन यूट्यूब चैनल माध्यमेन तथा P3Y NCR इंडिया फेसबुक माध्यमेन प्रतिदिनं प्रातः 11 सायं 7 च भूयमानम् इलेक्ट्रानिक् माध्यमेन कक्षायाः सूचनाम् अपि दास्यामि वा चैनलम् अनुसरणं कर्तुं हेतु प्रोत्साहितं करिष्यामि। परमजी मया प्रशिक्षितानां जनानाम् अपि सर्वाः कार्याः सफलाः भवन्तु, येन परमजीयः पराशक्तिः यशं सम्मानम् एदेतां मम अपि मानम् एधै। परमजी मम विद्यार्थीजीवनं तथा मम सन्तानानां विद्यार्थीजीवनवृत्तिः भूरि सफला भवन्तु, सुखकारी भवन्तु। एतस्मिन् सत्रस्य वार्षिकपरीक्षासु अधिकतमम् आत्मविश्वासी भवामि, अध्यापकानां मित्राणां च अधिकतमं सहयोगं लभै। अध्ययने अतिपरिश्रमं कर्वाणि, प्रतिदिनं विद्यार्थिनिवेदनं च पठामि। एतस्मिन् वार्षिकपरीक्षासु मम मनोबलम् एधै, चित्तस्य एकाग्रता स्तर एधै, बुद्धिशक्ति स्मरणशक्ति च एधावहि। एतत् सत्रम् अतीव सफलं सुखकारिं च भवतु। P3Y मासिक पत्रिका कैलेण्डरानुसार एतस्मिन् मासे भूयमाना सर्वाः P3Y कुशल विद्यार्थी कक्षासु अनुसन्धानकक्षासु उपस्थितं भूत्वा स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। वार्षिकपरीक्षोपरान्त स्व P3Y अनुभवान् परमधामम् आगत्य अथवा दृश्य वा श्रवण इलेक्ट्रानिक माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। फरवरी मासे भूयमाना अन्याः सर्वाः उत्सवाः P3Y कृत्वा भूरि सुखकारी भवन्तु इत्यर्थे अस्मिन् मासे मासिक शिवरात्रि, P3Y पूर्णमासी कक्षे, P3Y एकादशी कक्षे, अन्य उत्सव कक्षासु P3Y मासिक पत्रिका कैलेण्डरानुसारे अवश्यम् उपस्थिष्यामि। परमजी भवतः कृपया P3Y प्रभावेण च मम जनवरी मासम् अतीव सुखकारी अभवम् इत्यर्थे धन्यवाद परमजी, धन्यवाद परमजी, धन्यवाद परमजी। एतस्मिन् वर्ष 2025 जनवरी मासस्य सर्वान् सुन्दरान् अनुभवान् धरोहर पुस्तके लेखिष्यामि। दृश्य अथवा श्रवण इलेक्ट्रानिक माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। परमजी नियमित P3Y कृत्वा एतत् फरवरी मासम् अपि पूर्वमासेनापि अधिकतमं सुखकारी भवतु, इदं मम इच्छां पूरयत्। दशमे वाक्ये वदिष्यन्ति, इच्छा पूर्णमाना भवितुम् एव पकरे भेंट राशि यस्मिन् अपि मुद्रा भवान् अर्जनं करोति स्वयं निर्धारितं कुरु। परमजीयै दास्यामि, जलम् अर्पणं करिष्यामि, पुष्पम् अर्पणं करिष्यामि। एकादशवाक्ये वदिष्यन्ति, इच्छा पूर्णमाना भवितुम् एव एतस्मिन् मासे 11 नवीनानां जनानां केनापि माध्यमेन P3Y प्रशिक्षयामि। परमजीयै निवेदनं करिष्यामि यत् एतस्मिन् फरवरी मासस्य भवतः तथा मयि सर्वान् सुखदिच्छान् शीघ्रं पूर्णं भवन्तु। चरणं शरणं गच्छामि।